विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि। यः कारणाद् भजते स्म योग निद्रामनन्तजगदण्डसरोमकूपः आधारशक्तिमवलम्ब्य परां समूर्तिं गोविन्दमादिपुरुषं तमहं भजामि। यस्यैकविश्वसितकालमथावलम्ब्य जीवन्ति लोमविलजा जगदण्डनाथाः विष्णुर्महास इह यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि। भास्वानिथास्तु शकलेषु निदेशतेजः स्वीयं कियत् प्रकटयत्यपि तद्वदत्र ब्रह्माय एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि। यत्पारपल्लवयुगं विनिधाय कुम्भ वन्दे प्रणाम समये स गणाधिराजः विघ्नानिहन्तमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि। अग्निर्मही गगनमम्बुमरुतिशश्च कालस्तथात्ममनसीति जगत्त्रयाणि यस्माद् भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं